अयम् अस्माकं सुधांशु महोदयः सुधांशुशेखर मिश्रः यः सर्वेषां प्रियः सेवा मनोभावेन समाजसेवां कृत्वा जनप्रियः सञ्जातः। दानधर्मादिषु सः विश्वासं करोति, परन्तु यत्किमपि करोति टिप्पणी पुस्तिकायां लिखित्वा स्थापयति। दरिद्रेभ्यः वस्त्रदानं यदपि करोति तस्य छायाचित्रं स्वीकरोति। बुभुक्षितेभ्यः भोजनदानादि कार्याणि कृत्वा छायाचित्राणि गणमाध्यमेषु दिनपत्रिकासु च प्रकाशयति। इदानीं गणमाध्यमेषु सः व्यस्तः। फेसबुक, व्हाट्सएप, इंस्टाग्राम इत्यादिषु सः सर्वदा व्यस्तः। एतत् सर्वं दृष्ट्वा स्वर्गलोके देवगणस्य चर्चा प्रचलति। नारायण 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 प्रभु चक्रपाणिः विजयते। स्वागतं महर्षि। कः विशेषः ब्रह्मकुमारः? वदतु। प्रभो, भवतः कृते किं वा अज्ञातं किं वा अदृष्टम्? मर्त्यलोकस्य का वार्ता? हे गोलकविहारी, पृथ्वीलोके एकः मानवः अद्य चर्चायाम् अस्ति। समाजे दानधर्मादि महत् जनहितकरकार्याणि कृत्या स लोकप्रियः सञ्जातः। दारिद्र्येभ्यः वस्त्रदानं, बुभुक्षितेभ्यः भोजनदानं, मार्गाणा स्वच्छतादि कार्याणि करोति। परन्तु पश्यतु, अत्र विस्मयस्य कारणं किम्? हे प्रभु, तेन जनकल्याणं तु भवति, परन्तु प्रतिदिनं तस्य अहङ्कारः अपि वर्धते। जगत्पुरः स्वस्य दानवीरत्व प्रदर्शने सः व्यस्तः। पश्यतु, अग्रे किं भविष्यति? नारायण नारायण नारायण। तथास्तु। अरे कुत्र गच्छति? महाशय, दिनद्वयम् अभवत्। निःशुल्कं खादितम् आगच्छति। किञ्चित् भोजनं लभ्यते वा? किमपि न खादितं। गच्छ गच्छ गच्छ। किञ्चित् भोजनं ददाति महाशय। गच्छतु गच्छतु। अरे वत्स, आगच्छ। कीदृशः मनुष्यः भो? सः बालः किञ्चित् भोजनम् इच्छति, भवान् तं तर्जयति। किमपि ददातु। दिनद्वयात् किमपि न खादितवान्। वत्स, अत्र आगच्छ। अरे किञ्चित् खाद्यम् आनयतु। धन्यवादः महाशय। अरे वत्स, एकं छायाचित्रम्। भवान् शीतेन किमर्थम् उपविशत्? कम्पमानः। किमपि खादितवान् वा? न। किञ्चित् खाद्यम् आनयामि, खादति वा? दिनत्रयात् न खादितम्। अस्तु, तत् खाद्यं कम्बलमपि आनयतु। अस्तु, भवान् गच्छतु। भवतः कोऽपि नास्ति वा? भवान् अस्याम् अवस्थायां? कोरोना काले सर्वेपि मृताः महोदय। भगवान् अत्यन्त निष्ठुरः, मामेव तिक्तवान्। पुत्र वधू दप्तरः सर्वे आसन् मामेव त्यक्त्वा गतवन्तः। अहम् एकाकी अभवम्, मम कोऽपि नास्ति। धर्मः भविष्यति, भगवान् तव कल्याणं करोतु। एकं छायाचित्रम्।
प्रपार्श्वं गच्छामि। अस्तु, अहं साहाय्यं करोमि। भगवान् तव कल्याण करोतु। महोदय, किञ्चित् शृणोतु। वदतु महोदय। एकं छायाचित्रं नयामि। आश्चर्यं। समाजेस्मिन् सुधांशुशेखर सदृशाः बहवः जनाः सन्ति ये स्वस्य दानवीरत्वं प्रदर्शयन्ति, परन्तु आन्तरिकतया कोऽपि न करोति। स्वयं गणमाध्यमेषु चर्चिताः भवितुम् इच्छन्ति।